श्री वाल्मीकि रामायणं सुंदरकांडं सप्तपञ्चाशः सर्गः समुद्रम उल्लंघ्य हनुमतो जांबुवत् अंगद प्रभृतिभिः सुहृद्भिः सह समागमः। आप्लुत्य च महाभीगः पक्षवानिव पर्वतः भुजंगयक्ष गंधर्व प्रबुद्ध कमलोत्पलम् सचंद्रकुमुदम् रम्यम् सार्क कारण्डवम् शुभम् तिष्यश्रवण कादम्ब्र दम्ब मभ्रसैवलसाद्वलम् पुनरवसु महामीनम् लोहितांग महाग्रहम् ऐरावत महाद्वीपम् स्वातिहंस विलासितम् वात संघात जालोर्मी चंद्रांशो शिशिराम्बुमत् हनुमान परिश्रांता पुप्लुवे गगनार्णवम् ग्रसमान इवाकाशम् ताराधिपमिवोल्लिखन् हरन्निवस नक्षत्रम् गगनम् सार्कमण्डलम् अपारम परिश्रांतश्चाम्बुधिम् समगाहत हनुमान मेघ जालानि विकर्षन्निव गच्छति पाण्डुरारुणवर्णानि नीलमाञ्जिष्ठकानि च हरितारुणवर्णानि महाभ्राणि चकासिरे प्रविशन्नभ्रजालानि निष्क्रमश्च पुनः पुनः प्रकाशश्चाप्रकाशश्च चंद्रमा इव दृश्यते विविधाभ्रघनापन्न गोचरो धवलांबरः दृश्यादृश्यतनूर्वीरस्तथा चंद्रायतेम्बरे तार्ख्यायमाणो गगने स बभौ वायुनन्दनः दारयन्मेघवृन्दानि निष्पतश्च पुनः पुनः नदन्नादेन महता मेघस्वन महास्वनः प्रवरान् राक्षसान् हत्वा नाम विश्राव्य चात्मनः आकुलां नगरीं कृत्वा व्यथयित्वा च रावणम् अर्दयित्वा महावीरान् वैदेहीमभिवाद्य च आजगाम महातेजा पुनर्मद्धेन सागरम् पर्वतेन्द्रम् सुनाभं च समुपस्पृश्य वीर्यवान् जामुक्त इव नाराचो महावेगोऽभ्युपागमत् स किञ्चिदारात् सम्प्राप्ता समालोक्य महागिरिम् महेन्द्रं मेघसंकाशं ननाद स महाकपिः सपूरयामास कपिर्दिशो दश समन्ततः नदन्नादेन महता मेघस्वन महास्वनः शतं देशमनुप्राप्ता सुहद्दर्शनलालसः ननाद सुमहानादं लाङ्गूलं चाप्यकम्पयत् तस्य नानद्यमानस्य सुपर्णाचरिते पथि फलति वास्य घोषेण गगनं सार्कमण्डलं ये तु तत्रोत्तरे कूले समुद्रस्य महाबला पूर्वं संविष्ठिता सूरा वायुपुत्रदिदृक्षवः महतो वायुनुन्नस्य तो यदस्येव निःस्वनम् शुश्रुभुस्ते तदा घोष मुरुवेगं हनुमतः ते दीन मनसा सर्वे शुश्रुवो काननौकसः वानरेन्द्रस्य निर्घोषं पर्जन्य निनदोपमं निशम्य नदतो नादं वानरास्ते समन्ततः बभूवरुत्सुकाः सर्वे सुहद्दर्शनकाङ्क्षिणः जाम्बवांसहरिश्रेष्ठा प्रीतिसंघृष्टमानसः उपामन्त्र्य हरीन् सर्वानिदं वचनमब्रवीत् सर्वथा कृतकार्योऽसौ हनुमान्नात्र संशयः न ह्यस्या कृतकार्यस्य नाद एवं विधो भवेत्
तस्य बाहुरुवेगं च नना निनादं च महात्मनः निशम्य हरयो हृष्टा समुत्पेतुर्यतस्ततः तेनागाग्राणि शिखराक्षिखराणि च प्रहृष्टा समपद्यन्ता हनुमन्तं दिदृक्षवः। ते प्रीता पादपाग्रेषु गृहा शाखामवस्थिताः वासांसि च प्रकाशानि समाविद्यन्त वानरा गिरिगह्वरसंलीनो यथा गर्जति मारुतः एवं जगर्ज बलवान् हनुमान् मारुतात्मजः तमभ्रघनसङ्काशमापतन्तं महाकपिम्। दृष्ट्वा ते वानरा सर्वे तस्थो प्राञ्जलयस्तदा ततस्तु वेगवान् वीरो गिरिर्गिरिनिभाकपिः निपपाद्गिरिस्तस्य शिखरे पादपाकुले हर्षेणापूर्यमाणोऽसौ रम्ये पर्वतनिर्झरे छिन्नपक्ष इवाकाशात् पपात धरणीधरः ततस्ते प्रीतमनसा सर्वे वानरपुङ्गवा हनुमन्तं महात्मानं परिवार्योपतस्थिरे परिवार्य च ते सर्वे परां प्रीतिमुपागता प्रहष्टवदना सर्वे तमागतमुपागमन् उपायनानि चादाय मूलानि च फलानि च प्रत्यर्चयन् हरिश्रेष्ठं हरयो मारुतात्मजं विनेदुर्मुदिताः केचित् केचित् किल किलां तथा हृष्टा पादपशाखाश्च आनिन्युर्वानरर्षभा हनुमास्तु गुरून् वृद्धाञ्जाम्बवत् प्रमुखास्तदा कुमारमंगदं चैव सो वन्दत महाकपिः शताभ्यां पूजिता पूज्या कपिभिश्च प्रसादितः दृष्टा देवीति विक्रांता संक्षेपेण न्यवेदयत् निससाद च हस्तेन गृहीत्वा बालिना सुतं रमणीयेवनुद्देशे महेन्द्रस्य गिरेस्तदा हनुमानब्रवीत् पृष्टस्तदा तान् वानरर्षभान् अशोकवनिका संस्था दृष्टा सा जनकात्मजा रक्षमाणा सुघोराभिराक्षसीभिर्निन्दिता एकवेणीधरा बाला रामदर्शनलालसा उपवाच परिश्रान्ता मलिना जटिला कृशा ततो दृष्टेति वचनं महार्थममृतोपमं निशम्य मारुते सर्वे मुदिता वानरा भवन् छेदन्त्यन्ने नदन्त्यन्ने गर्जन्त्यन्ने महाबला चक्रु किल किला मन्ने प्रतिगर्जन्ति चापरे केचित् उच्छ्रितलाङ्गूला प्रहृष्टा कपिकुञ्जरा आयतांचित दीर्घाणि लांगूलानि प्रविभ्यधुः अपरे तु हनुमन्तं श्रीमन्तं वानरोत्तमं आप्लुप्त गिरिशृङ्गेषु संस्पृशन्ति स्म हर्षिता उक्तवाक्यं हनुमन्तमङ्गदस्तु तदाब्रवीत् सर्वेषां हरिवीराणां मध्ये वाचनमुत्तमाम् सत्त्वे वीर्ये न ते कश्चित् समो वानर विद्यते यदवप्लुत्य विस्तीर्णं सागरं पुनरागतः जीवितस्य प्रदातानस्त्वमेको वानरोत्तमा त्वत्प्रसादात् समेष्यामा सिद्धार्था राघवेणः अहो स्वामिनि ते भक्तिरहो वीर्यमहो धृतिः दृष्ट्या दृष्टा त्वया देवी रामपत्नी यशस्विनी दृष्ट्या त्यक्षति काकुत्स्था
शोकं सीता वियोगजं तदुंगदं हनुमन्तं जांबवन्तं च वानरा परिवार्य प्रमुदिता भेजिरे विपुला शिला उपविष्टा गिरेस्तस्य शिलासु विपुलासु चित्ते श्रोतुकामा समुद्रस्य लंघनं वानरोत्तमा दर्शनं चापि लंकाया सीताया रावणस्य च तत्तो प्राञ्जलयः सर्वे हनुमद्वदनोन्मुखा तस्थौ तत्रांगदा श्रीमान् वानरैर्बहुभिर्भृतः उपास्यमानो विबुधैर्दिवि देवपतिर्यथा हनुमता कीर्तिमता यशस्विना तथांगदेनां गदनद्धबन्बाहुना तथांगदेनां गदनद्धबाहुना मुदा तदाध्यासितमुन्नतं महन् महीधराग्रं ज्वलितं श्रियाभवत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदि काव्ये सुंदरकांडे सप्तपञ्चाशः सर्गः।